गलन्दः ऊर्मो देवता आसने विनियोगः अनन्ताधनाय नमः प्रणवस्य परब्रह्मरुचिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः ॐ ब्रह्मभूर्भुवस्वरं भगवदाज्ञया भगवद्गैङ्कर्यार्थं श्री गोविंद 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 श्रीरंगस्योत्तरे दिक्प्रदेशे शोभनस्तागमदाचार्याणां सन्निधौ प्रभवादिसृष्टिसंवत्सराणां मध्ये दक्षिणादिने पुष्यमासे शुक्लपक्षे अद्य दशम्यां शुभजतो वासरः निवादस्य श्री पद्मावती गोदा समेत स्वर्णगिरि वेंकटेश्वर स्वामिनः कृपया प्रीत्यर्थं संकल्पित गौरव कृष्णानामधेयस्य वैभव कृष्णानामधेयस्य एतेषां सह कुटुम्बानां यजमानस्य गोत्रोद्भवस्य एवं सह कुटुम्बानां सबान्धवानां संकल्पितानां भक्तजनानां च నమస్కారం చేసుకుని చక్కగా సంకల్పాన్ని చెప్పండి. మమ అస్మాకం సహకుటుంబానాం సబాంధవానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య ఫల పురుషార్థ सिद्ध्यर्थं मम आध्यात्मिक आदिदैविक आदिभौतिक तापत्रय शमनार्थं मम राजद्वारे दिग्विजय सिद्ध्यर्थं मंगलविदानां समस्त भक्तजनानां क्षेमस्तैर्यविजयापजायरारोग्य अष्टैश्वर्य धनधान्यानन्दाद्यर्थं स्वर्णगिरि क्षेत्राभिवृद्ध्यर्थं लोककल्याण प्राप्त्यर्थं संकल्पित तिरुप्पावण सेवा किंचित् किंचित् जलं निक्षिप्य देवतुलेन मूलाद्रव्याणि डरीगाक्षाय नमः तदङ्गस्वामिनः ध्यानं विना वेङ्कटेशं धनाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि अखिल भुवन जन्मस्थेम भंगादिलीले विनतविदभूतव्रातरक्षैक दीक्षे ध्यायामि ध्यानं समर्पयामि आवाहयामि तयोः वर्घ्यं समर्पयामि पादयोः वाक्यं समर्पयामि योपश्यवतमोरजस्तस्य बाधयते हनः तस्मारङ्गमामुभो यस्य क्षयाय जन्मदा औपचारिकस्नानं समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमादिविलेपनद्रव्याणि समर्पयामि अथ पुष्पैः पूजयामि ॐ केशवाय नमः ॐ माधवाय नमः ॐ विष्णवे नमः ओम त्रिविक्रमाय नमः ओम श्रीधराय नमः ओम पद्मनाभाय नमः ओम शंकरधराय नमः ओम प्रद्युम्नाय नमः ओम पुरुषोत्तमाय नमः ओम नारसिंहाय नमः ओम जनार्दनाय नमः ओम हरये नमः श्रीकृष्णवर ब्रह्मणे नमः नानाविध परिमल अरतं पृथिव्यामेश्व नरमृताय जातमग्न्यो मम देवदेवानन्तरं दिवस्यत्वादविजप्रथमेऽस्मिनोर्वागभ्याम् उष्णहस्ताभ्यामाददे मध्ये मध्ये वाणीयन्दमर्पयामि हस्तौ वृक्षालयामि ताम्बूलन्दमर्पयामि सर्वोपचारान् वानो अर्षति अर्षतीत्यर्षति विप्रस्य धारया धारया कविः कविरिति कविः आपवमाना पवमानधारया धारय रयिं रयिं सहस्रवरदसं सहस्रवरदसमिति सहस्रवरदसम् अस्मै इन्दो अस्मै इत्यस्मै इन्दो स्वाभवम् इंदो इति इंदो स्वाभवमिति सु आभवम्
जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेजो समवेतादिजुत्सवः धर्मक्षेत्रे कुरुक्षेत्रे समवेतादिजुत्सवः ॐ स्वस्ति श्रीनिवासक शिखरिमाला कुलस्य नाथमुखबोधनिधि वीधिकुलसाभरण सत्त्वनिधि तत्त्वनिधि भक्तिगुणपूर्ण श्रीशैलपूर्ण गुणवसंवद परमपुरुष कृपापूर्ण विप्रमदुङ्गशृङ्ग गलद्गगनगङ्गा समालिङ्गितस्य श्रीमादिकगुणरामानुजमुनिनामाङ्कितबहु भूमाश्री समेतस्य श्रीमतो वेङ्कटाचलस्य शिखरिशेखरमहाकल्पशाखी ॐ स्वस्ति श्रीनिवासगद्यश्रवणानन्तरं दिव्यप्रबन्धमवधारय मन्नोयिलिङ्गे मनवालमामुनिवन् பொன்னடியாம் செங்கமல போதுகளை குரு பிரபலட்சுதே மாதாரிய குருகமே கோவிந்தா